श्री गुरुभ्यो नमः। हरिः ओम्। ॐ नमो भगवते वासुदेवाय। ॐ श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च। दक्षो विरिञ्च तनयोऽथ मनोस्तनूजा लब्ध्वा प्रसूतिमिह षोडश चापकन्याः। धर्मे त्रयोदश दधौ पितृषु स्वधां च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे। मूर्तिः धर्म गृहिणी सुषुवे भवन्तं नारायणं नरसखं महितानुभावम् यज्जन्मनि प्रमुदिताः कृततुर्यं मघोषाः पुष्पोत्तरान् प्रववृषुर्मुनुवुः सरोगाः। दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यैः पर्याय निर्मिततपः समरौर्ध्ववन्तौ शिष्टैककङ्कटममुन्ययत निहतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मम् त्वं भ्रातृमान् बदरिकाश्रममध्यवासीः शक्रोऽथ ते दशमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं परिगायमारम् कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः विध्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वं भीतस्त्वयाथ जगदे मृदुहासभाजा। भीत्यालमङ्गजवसन्तसुराङ्गनावः मन्मानसद्विहजुषद्विमिति ब्रुवाणः त्वविस्मतेन स्वविस्मयेन परितः स्तुवतामर्थैषां प्रादर्शयस्व परिचारककातराक्षीः यं सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तान् त्वया च जगृहुस्त्रपयैव सर्वासि गर्वशमनीं पुनरुर्वशीं ताम् दृष्ट्वोर्वशीं तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवन् महिमावमर्शात्। एवं प्रशान्त रमणीय तव तरावतारात् त्वत्तो दिको वरद कृष्ण तनुस्त्वमेव दक्षस्तु धातुरति लालनयारजोन्दः नात्यादृश धृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धस भवत्तनुमेव सर्वम् यज्ञे च वैरपिशुने स्वसुताव्यनियमानीत क्रुद्रेष्वद्रेशमर्दितमुखसतुं कृतविशीर्षः देवप्रसादितहरादथलब्धजीवः त्वत्पूरितः कृतवर
पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश इति श्रीमन्नारायणीये नरनारायणावत वर्णनम् दक्षयागवर्णनं चेति षोडशं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ सप्तदशं दशकं ध्रुवचरितवर्णनम्। उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्यासु नीतिरिति भर्तुरनातृदासा त्वामेव नित्यमगतिः शरणं अंके पितुः सुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरच्या दुःसन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति भारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बां सापि स्वकर्म गतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवेश संस्थ्य आकर्ण्य सोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्ट नारद निवेदित मन्त्रमार्गः स्वामारराध तपसा मधुकाननान्ते ताते विषण्ण हृदये नगरीं गतेन श्रीनारदेन परिसान्त्वित चित्तवृत्तौ बालस्त्वदर्पितमनः क्रमवर्धितेन निन्ये कठोर तपसा किल पञ्चमासान् तावत् तपोबल निरुच्छ्वसिते दिगन्ते देवार्तीर्थस्त्वमुदयत् करुणार्धचेताः त्वद्रूपचिद्रसनिलीनमते पुरस्तात् आविर्बभूविथ विभो गरुडाधिरूढः त्वद्दर्शन प्रमद भारतरङ्गितन्तं दृग्भ्यां निगमनमिव रसायने ते तुष्टूषमाणमवगम्य कपोलदेशे संस्पृष्ट वानसिदरेण तथादरेण त्वावत् विबोध विमलं प्रणुवन्तमेनम् आभाषतास्त्वमवगम्य तदीय भावं राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्यूचिषि त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिल जनो नगरीमुपेतः रेमे चिरं भवदनुग्रह पूर्णकामः ताते गते च वनमादृत राज्यभारः यक्षेण देव निहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्ध निरतो विरतो मनोक्त्या शान्त्या प्रसन्न हृदया धनरुदातुपेतात् त्वद्भक्तिमेव सदृढामरुणोन्महात्मा अन्ते भवत् पुरुषनीत विमानयातः
मात्रा स्म समन् ध्रुवपदे मुदितोऽयमास्ते एवं स्वभृत्य जनपालनलोलधीस्त्वं वातालयाधिपनिरुन्धि ममामयौगान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ अष्टादशं दशकं ऋतुचरितवर्णनम्। जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतस्रवेन नामा तद्दोषव्यतिथमतिः सराजवर्यः त्वत्पादे निहितमनावनङ्गतोऽभूत् पापोपेक्षितीतलन पालनाय वेनः पौराद्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्यरौपीत् सम्प्राप्ते हितकथनाय ताप सौघे मत्तोऽन्यो भुवनपतिर्न कश्चतेनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनाय नायिवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षे परिमथिता दथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथुरिति तापसोपदिष्टैः सूताद्यैः परिणुत भावि भूरि वीर्यः वेनार्त्या कबलित सम्पदं दरिद्रीम् आक्रान्तान् निज धनुषा समामकाशीः भूयस्तान् निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनो मधुदुहस्त्वम् आत्मानैयजति मुखैस्त्वयि त्रिधामन् आरब्धे शतमतवाजिमेधयो यागे स्पर्धालुशतमख सत्यनीच द्वेषः हत्वा स्वन्तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तम् वह्नौतं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपमैक्षता स्वयं स्वम् तद्दत्तौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रास्तं मुनिनिवहं हितानि शंसन् ऐक्षिष्टा सनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्
पृथुवपुरीश सत्वरं मे रोगौघम् प्रशमय वातगेहवासिन् इति श्रीमन्नारायणीये ऋतुचरितवर्णनं नाम अष्टादशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ एकोनविंशं दशकं प्राचेतसकथानुवर्णनम्। पृतोस्तु नप्ता पृथुधर्मकर्मटः प्राचीनबर्हेर्युवतौ शतधृतौ प्रचेतसो नाम सुचेतसस्तुतान् अजीजनत्तवत् करुणाङ्कर्हुरानिव पितुः शुश्रूषा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं मनोहरम् तदा भवतीर्थमद्विदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशत् भक्ततमस्तवत्सवम् स्तवन् जपन्तस्तममी जलान्तरे भवन्तमासे विशतायुतं समाह भवत्सुखास्वादरसादमीश्वियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषामतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवदात्मता ययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पतगेन्द्रवाहनः विराजी चक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदंशित द्वितिः प्रचेतसां तावत याचतामपि त्वमेव कारुण्यभराद्वरानदाः भवत्विचिन्तापि शिवाय देहिनां भवत्वसौरुद्रनुतिश्च कामदा अवाप्य कान्तान् तनयां महीरुहां तया रमध्वन् दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तत्क्षणाक्षत्मां प्रयास्यथेति यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तान् तनयामवाप्यताम् त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदन्तताविदः त्वमीश वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम एकोनविंशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ विंशतितमं दशकम् ऋषभयोगीश्वरचरितवर्णनम्।
प्रियव्रतस्य प्रियपुत्रभूतात् आग्नेध्रराजादुदितो हि नाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधावर्षिशिव विश्वमूर्ते नाभिप्रियायामत मेरुदेव्यां त्वमंशतो भूर्ऋषभाभिधानः प्रभाविताशेषजनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदन्ते इन्द्रस्वदुष्करं कृतादमर्षात् ववर्षनास्मिन् न जनाभवर्षे यथा तथा त्वन्निजयोगशक्त्या स्ववर्षमेन ददासु सुवर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् अथोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतन्तनौजां येषां क्षितीशोऽभ्यरतोऽग्रजन्मा न वा भवन् योगिवरा नवान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वशीतिस्तव शेषपुत्राः तपोबलाद् भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गं स्वयं गतः पारमहंस्यवृत्तिम् अथा जडोन्मत्तपिशाचचर्यां परात्मभूतोऽपि परोपदेशां कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्नां महीनात्मरसाभिलीनः क्षयोव्रतङ्गो मृगकाकचर्यां चरन् चरन्नाप्य परं स्वरूपं दवाहृताङ्गः काचले त्वं तापान् ममापाकुरुवातनाथ इति श्रीमन्नारायणीये वृषभयोगीश्वर चरितवर्णनं नाम 20तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। अथ 21तमं दशकं जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनम्। मध्योद्भवे भुवैलावृतनाम्नि वर्षे गौरी प्रदानवनिता जनमात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानम् सङ्कर्षणात्मकमदीश्वर संश्रये त्वाम् भद्राश्व नामक इलावृत पूर्ववर्षे
भद्रश्रवोभिर्ऋषिभिः परिमूयमानम् कल्पान्तगूढ निगमोद्धरणप्रवीणम् ध्यायामि देवहयशीर्षतनुं भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिनिर्च्छेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्ध ध्यानप्रदन्नरहरिम् भगवन् भवन्तम् वर्षे प्रतीचि ललितात्मनि केतुमाले लीला विशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणम् तस्याः प्रियाय धृतकामधनुं भजे त्वाम् रम्ये ह्युदीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथ मनुवर्य सपर्यमाणम् भक्तैकवत्सलममत्सर हृत्सुभान्तम् मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षं हिरण्मयसमादृव वर्षं हिरण्मयसमाह्वयमौत प्रातं राहं वर्षं हिरण्मयसमाह्वयमौहराहम् आसीनमद्रिधृतिकं कर्मठकामटाङ्गं संसेवते पितृगण प्रवरोर्यमायं त्वां भजामि भगवन् परचिन्मयात्मन् किञ्चोऽत्र तरेषु पुरुषु प्रियया धरण्या संसेवितो महितमन्त्रमुतिप्रभेदैः दंष्ट्राग्रदृष्ट घनपृष्ठ वर्ष्मा त्वं पाहि विज्ञनुत यज्ञराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यं वर्षे संसेवितो हनुमता दृढ भक्तिभाजा सीताभिराम परमाद्भुत रूपशाली रामात्मकः परिलसन् परिपाहि विष्णु श्रीनारदेन सह भारतकन्धमुख्यैः त्वं सांख्य योगनुतिभिः समुपास्यमानः आकल्पकालमिह साधु जनाभिरक्षी नारायणो नरसकः परिपाहि भूमन् प्लाक्षेकरूपमयि शाल्मलइन्दुरूपं द्वीपे भजन्ति कुशनामणिवन्ति रूपं क्रौञ्चेम्बुरूपमथ वायुमयं च शाके त्वां ब्रह्मरूपमपि पुष्करणान्योलोकाः सर्वैर्द्रुत्वादिभिरुडुप्रकरैर्ग्रहैश्च पुच्चादिकेष्ववयवेष्वभूकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धिनरकं नम सिन्धुशायिन् पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ
इति श्रीमन्नारायणीये जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनं नाम एकविंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ द्वाविंशतितमं दशकम् अजामिलोपाख्यानम्। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमी। गुरोर्गिरा काननमेत्य दृष्टवान् सुदृष्टशीलां कुलटां मदाकुलाम्। स्वतः प्रशान्तोऽपि तदा कृताशयः स्वधर्ममुत्सृज्य तया समारमन्। अधर्मकारी दशमी भवन् पुनः दधौ बभवन्मनामयुते सुते रतिम्। समृत्युकाले यमराज किङ्करान् भयङ्करां स्त्रीभिलाश्च अभिलक्षयन्ति या। पुरा मनाक्स्मृतिवासनाबलात् जुहाव नारायणनामकं सुतम्। दुराशयस्यापि तदा त्वदीयनामाक्षरमात्रवैभवात् पुरोभिपेतुर्भवदीय पार्षदाः चतुर्भुजापीतपटा मनोरमाः। अमुञ्च सम्पाश्य विकर्षतौ भटान् विमुच्यते त्यारुदुर्बलादमी। निवारितास्ते च भवज्जनैस्तदा तदीयपापन्निखिलन्यवेदयन्। भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्ड नमस्ति पण्डिताः। न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे। श्रुतिस्मृतिभ्या विहिता व्रतादयः पुनन्ति पापन् लुनन्ति वासनाम्। अनन्तसेवातु निकृन्ततिद्वयीम् इति प्रभो त्वत्पुरुषा बभाषिरे। अनेन भो जन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता। यदग्रहीन्नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे। नृणामबुद्ध्यापि मुकुन्द कीर्तनम् दहत्य गौघान् महिमास्य तादृशः। यथाग्निरेधांसि यथौषधं ददान् इति प्रभो त्वत्पुरुषा बभाषिरे। इतीरितैर्याम्य भटैरपाश्रिते भवद्भटानां च गणे तिरोहिते। भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ। स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति। स्वकीयभृत्या न निशिष्यदुच्चैः सदेव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते।
नारायणाखिल गुरो भगवन्नमस्ते। अथ त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतूपाख्यानं च। प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनौ व्यदित सर्गविवृद्धिकामः आविर्बभूवित दत्तता रसदष्टबाहुः तस्मै वरन्ददिताञ्च धूमसिकनीम् तस्यात्मजास्त्वयुतमीश पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये स मुमोच शापम् भक्तोत्तमस्वशनिरनुग्रहमेव मेने षष्ट्या ततो दुःखी सृजतः कलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्णितमजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रहीन्द्रपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्घैरमुह्य तव सस्तव मायमयासौ तन्नारदस्तसममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् तस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्चन विधौ नृपतिं यद्युक्तः स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा तोषाय शेषवपुषो ननुर्ते तपस्यन् विद्याधराधिपतितां सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्ध गणावते वृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापन् गुणगणं तव सन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणन्नः नूनं सरूप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नुमयाभिषेपे निःसम्भ्रमस्त्वयमयाचितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्या तत्त्वं कथनैः समरे विचित्रम् शत्रोरपि भ्रमणपास्य गतः पदन्ते त्वत्सेवनेन दितिरिन्द्रवधोद्यतापि तान् प्रत्युतेन्द्र सुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभयदैव भवन्निषेवा
तादृशस्त्वमवमां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतोपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।